व्यंकटेश स्तोत्रम। व्यंकटेश वासुदेव प्रद्युन्मोमित विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपति कृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुंडरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीना वरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। व्यंकटेश वासुदेव प्रद्युन्मोमित विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपति कृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुंडरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीना वरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय
कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेंकटेश वासुदेव प्रद्युन्मोमितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतान्ना भयकृदभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेंकटेश वासुदेव प्रद्युन्मोमितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतान्ना भयकृदभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे
रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। व्यंकटेश वासुदेव प्रद्युन्मोमितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके ततत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। व्यंकटेश वासुदेव प्रद्युन्मोमितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके ततत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं
व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेश वासुदेव प्रद्युन्मोमितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीना वरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेद् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेश वासुदेव प्रद्युन्मोमितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीना वरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेद् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा
सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेंकटेश वासुदेव प्रद्युन्मोमितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीना वरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेद् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके ततत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेंकटेश वासुदेव प्रद्युन्मोमितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीना वरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेद् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके ततत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं
सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेश वासुदेव प्रद्युन्मोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेश वासुदेव प्रद्युन्मोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्र प्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं
भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेश वासुदेव प्रद्युन्मोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्रप्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेद् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेश वासुदेव प्रद्युन्मोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्रप्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेद् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके
ततत् प्राप्नोत संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेश वासुदेव प्रद्युन्मोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्रप्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेद् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टं लोके ततत् प्राप्नोत संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेश वासुदेव प्रद्युन्मोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्रप्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेद् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात्
बद्धो मुच्यते बंधनात् यद्यदिष्टतं लोके ततत् प्राप्नोत संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेश वासुदेव प्रद्युन्मोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्रप्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पाप तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टतं लोके ततत् प्राप्नोत संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेश वासुदेव प्रद्युन्मोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्रप्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पाप तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान्
निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टतं लोके ततत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेशो वासुदेव प्रद्युन्मोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्रप्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पाप तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टतं लोके ततत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेशो वासुदेव प्रद्युन्मोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्रप्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पाप तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि
भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टतं लोके ततत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटेश वासुदेव प्रद्युन्मोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनशैव नारायण अधोक्षजः श्रीधरं पुण्डरीकाक्षं सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोळपुत्रप्रियशान्तो ब्रह्मादीनावरप्रदः श्रीनिधि सर्वभूतान्ना भयकृतभयनाशनः श्रीराम रामभद्रश्व भवबन्धेकमोचकः भूतावासो गिरावास श्रीनिवासाय श्रीपति अच्युतानन्दो गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिम् इतीदं कीर्तितं यस्यं विष्णुरमिततेजसः त्रिकाले या पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेद् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयनास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टतं लोके ततत् प्राप्नोत् संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं व्यक्तं वैकुण्ठमुक्तं स्वामी पुष्करनीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। श्रीकृष्णार्पणमस्तु।